Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Om. Om. Thanks to the Lord. Thanks to all the Mahatmas in this session of memorizing chapter 1 practice. Let us start. Okay, so Sanya, you had joined first, so let's start first with you. Should I start from the beginning? Okay, you can start from Saumadattis. सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्वदमेतेषां बलं भीमाभिरक्षितम् Artharashtran. धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच Sahasaivaphya सहसैवाभ्यहन्यन्त सशब्दस्तु मुरोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः Prithivipate. पृथिवीपते उवाच पार्थ पश्येत् सौमन् Drupado. द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः Again. शङ्खान् Prithivipate. पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् सघोषोद्धार्तराष्ट्राणां हृदयानि व्यदारयत् Dhananjayaha. धनञ्जयः पौण्ड्रं दध्मो महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयो राजा Asminrana. अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय Uvacha. उवाच पार्थ पश्येतान् समवेतान् कुरूनिति Sanjaya Uvacha. सञ्जयोवाच एवमुक्तो ऋषिकेशः Another Sanjaya Uvacha. सञ्जयोवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्य Maharathaha. महारथः अस्माकं तु विशिष्टाये तान् Shikhandi cha. शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च Asmakam to Vishishtai, that is Maharathaha. And then it is Asmakam. This is singular. Maharathaha. Hmm. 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 Continue. Maharathaha. महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते Mahikshitam.
महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति प्रदध्मतुः प्रदध्मतुः पाञ्चजन्यो हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दध्मो महाशङ्खं भीमकर्मावृकोदरः प्रियचिकीर्षवः प्रियचिकीर्षवः सञ्जयोवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोः योद्धुकामान् योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र well समागताः done excellent very well done Nitya continue from where she left Yotsyamana योत्स्यमानानवीक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः पश्यैतां सञ्जयोवाच पश्यैतां पश्- पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं and तमुं पश्यैतान् पश्यैतान् पाण्डुपुत्राणाम् no पश्यैतां पाण्डुपुत्राणां you said now another पश्यैतान् पश्यै Pashyaitam, that is Panduputrana. Then Pashyaitan, Uvacha, उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति so Pashyaitan, पश्यैतान् समवेतान् कुरूनिति Pashyaitam, पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूर Viryavan, which वीर्यवान् is it the fifth श्लोक or the sixth श्लोक? fifth one, Sorry? fifth one, five. काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैभ्यश्च नरपुङ्गवः Yatha Bhagam, यथा भागमवस्थिताः सहसैवाभ्यहन्यन्त Yatha Bhagam, यथा भागमवस्थिताः सेनयोर्नत् Yatha Bhagamavasthitaः. यथा भागमवस्थिताः अयनेषु च अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु do it again. Yatha Bhagam, यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य Shankhan Dadmau, शङ्खं दध्मो प्रतापवान् तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहना no. Shankhan Dadmau Pratapavan, then शङ्खं दध्मो प्रतापवान् Simhanadam, सिंहनादं विनद्योच्चैः शङ्खं दध्मो प्रतापवान् I can't remember the starting of the 13th sloka. Tata Shankascha. ततः ततः शङ्खाश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् पृथिवीपते पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां
हृदयानि व्यदारयत् नभः पाण्डवः पाण्डवः प्रवृत्ते प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा so do वाक्यम् it again पाण्डवः पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच so much difficult they don't ask. Okay, your memorizing is perfect only, both Sanya, Nitya. We are just trying little tougher ways, that's all. Okay. Continue. सेनयोरुभयोर्मध्ये रथौ स्थापयामीच्युत यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् परमेश्वासः परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्विकिश्चापराजित द्रुपदो see again that same mistake. Satyakischa parajita you are saying. What you should say? पराजितः द्रुपदो याश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः गुडाकेशेन गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षितान् उवाच पार्थ पश्येत सर्वेषां च मही सर्वेषां च महीक्षितान् महीक्षितां not महीक्षितान् महीक्षितां correct. उवाच पार्थ पश्येतान् समवेतान् कुरूनिति Well done, excellent, well done, good pronunciations, good memory, well done. But don't go yet. Priyansh has to go early, right? Give me a few minutes, Priyansh. I'll come back to you. Shrikar, let's have you. Tatra, no, sorry, you don't have that. 25, right? Okay, let's start. Bhimabhirakshitam. भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् उर्वृद्धः पितामहः विराटश्च सौमदत्तिस्तथैव च अन्ये विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च another विराटश्च सौमदत्तिस्तथैव च that is Vikarnascha, darling. विराटश्च God. Okay, Dhrishtadyumno धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः. Now what are two Viratascha? The fifth one and what was the other one? Viratashcha Satyakishcha Parajita. 17. But say the first one. Viratascha is which one? Fifth one. Drupado. Yeah, Say that Viratascha. Viratashcha Kashirajascha Vidyavan. No, darling. No. That is Drishtaketushchekitana. Viratascha. Viratascha. Drishtadyumno Virat Satyakishcha Parajitaha. No, darling. That's one. The previous one. The fourth one. Yuyudhano. Yuyudhano Viratascha Tirupadascha Maharathaha. Say the other Viratascha now. Where is that one? Other one is at number 17. 17.
धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः Now pause. Now the first. Only say the after Viratascha. Viratascha. विराटश्च सात्यकिश्चापराजितः Okay. Second one. विराटश्च काशीराजश्च विराटश्च द्रुपदश्च महारथः Again. The second one. विराटश्च सात्यकिश्चापराजितः First one. विराटश्च द्रुपदश्च महारथः Continue. विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् Priyachikirshavaः. प्रियचिकीर्षवः सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये द्रौपदेयाश्च सर्वशः पृथिवीपटे सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् Excellent. Well done. Well done. Varshaji, Priyachikirshavaः. It's Sanjaya Vacha Eva Mukto. Not. Oh, he went to Drishtva. Oh, Yeah. Oh, thank you. Thank you for pointing. I just, darling, we realize the mistake now. Yes. Let's do it again. Priyachikirshavaः. Sanjaya uvacha evam uktva ऋषिकेशम् Evam uktva no. एवं मुक्तो ऋषिकेशः. Thank you, Sanya. Thank you, Alkaji. Big laps over there from my side. Sorry. Okay, start again. Priyachikirshavaः. Sanjaya uvacha evam mukto ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर् मध्ये स्थापयित्वा रथोत्तमम्. Good. Well done. Well done. Well done. Alkaji. सेनयोरुभयोर्मध्ये रथं स्थापयामेच्युत यावदे. Another one. सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्. Another सेनयोर्. सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् एतान् न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महीकृते. कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्. कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन. कुलक्षये अहो बत महत् पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः. Continue. यदि मामप्रतीकारं संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डो महति स्यन्दने स्थितौ माधवः
महति स्यन्दने स्थितौ Hmm. माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन पृथिवीपते पृथिवी धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः No. पृथिवीपते सौभद्रश्च सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोद् महीपते द्रुपदो द्रौपदेयाश्च ऋषिकेशं ओय ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच Let's do again. महीपते महीपते सेन no, I'm not getting it, Varshaji. अर्जुन उवाच अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयामीच्युत यावदेतान्निरीक्षेऽहं योद्धुकाम् भीष्माभिरक्षितम् पर्याप्तं त्विदमे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः सम्बन्धिनस्तथा श्यालास् शाला सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन येषामर्थे काङ्क्षितन्नः राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च शोकसंविघ्न मानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा. Well done, well done. Oh wow, that was, I didn't expect it will come to me, so it was good for me. Thank you, Varshaji, thank you. Kriyansh, let's begin. Kriyansh, it's 1 to 20, right, for you? Yeah. Okay. Kashyascha. काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च भीमाभिरक्षितं पर्याप्तं भीमाभिरक्षितं अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि मम सैन्यस्य सैन्यार्थं ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः
व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं विजयम् अनन्तविजयं यं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यस्तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः पदर्थे त्यक्तजीविताः नानाशस्त्र विराटश्च again please विराटश्च द्रुपदश्च महारथः विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः वीर्यवान् काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकन्तु विशिष्टाये तानि बोधद्विजोत्तम पञ्चवानीकं व्यूढन् दुर्योधनस्तदा Did you say Panchava? What did you say? पाण्डवानीकं व्यूढन् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् द्रौपदेयाश्च सर्व एव महारथाः द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् शङ्खं दध्मौ प्रतापवान् अतः शङ्खाश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् दिव्यौ शङ्खौ प्रदध्मतुः ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव Start again. Divyau Shankhau प्रदध्मतुः पाञ्चजन्यौ देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा. Well done. You have still 15 minutes, so don't go. You can chant with others. Okay, don't go. Darshan, come over. Let us start. I want to hear Drupado द्रौपदेयश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् ऋषिकेशं तदा वाक्यम् इदमाह महीपते. Continue, not to pause. अर्जुन उवाच सेनयोरुभयोर्मध्ये रथौ स्थापयमेच्युत युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः धृष्टकेतुश्चेकितानः काशीराज
Could you repeat it? Draupadeyascha. सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः Another Draupadeyascha. सर्व एव महारथाः अस्माकं Madarthe. जीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः Yudhishthiraha. नकुलः सहदेवश्च सघोषमणिपुष्पकौ Saghosha. Sughosha. Say again, Nakula. नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः Kairmaya. Kairmaya. सह योद्धव्यम् अस्मिन् रणसमुद्यमे Na samudhya. Not samudhya. Samudhya. समुद्यमे योत्स्यमानानमेक्षेऽहं I corrected. Hey, wait. Yotsamanan. योत्स्यमानानमेक्षेऽहं No. It's not make sure or anything. Read it. Open the book. Read it correctly. Yotsamanan. Read. Darshan. योत्स्यमानानमेक्षेऽहं Is it make share? Open your eyes. Yotsamanan. What is written over there? योत्स्यमानानमेक्षेऽहं And why have we not how? That also I've corrected yesterday. How do you say? Yotsyamanana veksheham. So many times we correct. Every day for past 3 days we are correcting this. Yotsyamanana veksheham. योत्स्यमानानमेक्षेऽहं Aveksheda. Avekshe. योत्स्यमानानवेक्षेऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः Sarvashaf. पृथिवीपते सौभद्रश्च महाबाहुः Dhartarashtrasya. दुर्बुद्धेः Durbudhehe. युद्धे प्रियचिकीर्षवः Why you have to peep and see? You're not chanting well, okay? You're peeping in the book often. What did you see after peeping in the book? Still, after peeping in the book, you couldn't figure it out, right? Where it is? Yuddhe priyachikirshavaha. Sanjaya. सञ्जय उवाच एवमुक्तो हृषीकेशः गुणाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् Apitrailokya. Oh, sorry, you don't have that. Sorry. I just Nabhascha. पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः Mahaprana. ध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः Dhanurudyamya. Alpaprana. धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा See, when I tell the correction, you should not repeat it. You should work on it. But every day I'm correcting the same mistake every day. There is no change coming. You have to reflect on it, darling. Let's try again. Uthavyavasthitan.
दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते कपिध्वजः ते प्रवृत्ते महाप्राण कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः धनुरुद्यम्य अल्पप्राण डालें. धनुरुद्यम्य पाण्डवः Not feel bad and cry that you didn't get prize and you lose. Okay, then you should not feel, because I have to see effort. How many times now in this session only I corrected? The dhamya is not changing. Kashyascha. परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो No, Mahaprana. धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः. Okay, good. So now what is happening is pronunciations. Alpa prana, Mahaprana issues are coming up. You'll have to work up. Don't go. When only your time is there 6:20, you have 10 minutes. So you'll still participate to revise. Okay. Vismay, come over. Okay. Let us begin. Sanjaya Uvacha. Which one? Is it the 24th one or the second one? Second. Very good. Sanjaya Uvacha Dhrishtvā tu Pandavāni No, not Drishtva. Alpa prana. Dhrishtvā tu Pandavānikam Yudhan Duryodhanastada Acharyamupasangamya Raja Vachanam Abravit Pashyeta. Jivitaha. What? Yakta Jivitaha. Yakta Jivitaha no. Madarthe. Madarthe Tyakta Jivitaha Nana Shastra Praharanaha Sarve Yuddha Visharadaha Aparyaptam Tadasmakam Balam Bhishmabhirakshitam Paryaptam Vidame Tesham Balam Bhimabhirakshitam Ayaneshu cha Satyakishchaparajitah Drupadau Draupadeyascha Sarvashah Prithivipate Saubhadrashcha Mahaprana. Saubhadrashcha Mahabahuhu Shankhan Dadmuh Prithak Prithak Mahaprana. Prithak Sago Shodhartha Rashtranam Hridayani Vyadarayat Nabhashya Yotsyamanana Veksheham Yaeteka Samagataha Dhartarashtrasya Dhartarashtrasya Durbuddhehe Yuddhe Prichikishavaha Shikhandi cha Maharathaha Drishtadyumno Viratascha Satyakisha Parajitaha Drupado Draupadeyascha Sarvashah Prithivī Nayaka mama sainyasya Sanyartham tan bravimite Bhavan Bhishmasya Karnasya Krupasya Samitinjaya Ashwathama Vikarnasya Somadattis Tathaiva cha Shishyena. Anybody remembering?
Tava Shishya. Correct. Tava Shishyena Dhimata. I just don't know what's after that. But you know it. You just say repeating in the same tune, you will get it. Tava Shishyena Dhima. Tava Shishyena Dhimata. No. Closer, closer. Tava Shishyena Dhimata. Tava Shishyena Dhimata. Vyudha. Vyudhan Drupada Putrena. Wait. Don't see. You are getting it. Just scratch your brain little. You are getting it. You have memorized excellent. Tava Shishyena Dhimata. Pashyaitam. Atra Shura. Atra Shura. Oh, Vyudhan Drupada Putrena. Tava Shishyena. That's what I'm saying. You will get it because it was stuck. And then we can't see anything. Okay. No, because it's half the word, I don't know. No, you know it. Your memorizing is. I'm just increasing little bit the tougher situation. That's it. Nothing. Atra Shura Maheshwasaha Bhimarjuna Samayuthi Yuyuthano Viratascha Drupadascha Maharathaha Balam. Balam which one? Is it the second line of the 10th one or the third line? First line. Balam Bhishma Bhirakshitam. Brilliant. Continue or do I? Just chant that line and keep it. Paryaptam Tvidame Tesham Balam Bhima Bhirakshitam. Excellent. I'm so proud of you, Vismay. You worked out on all your weaknesses. And I didn't have to correct your Mahapranas today again and again. Excellent, and memory-wise, excellent. Well done. From what it was to what it is today, very, very well done. Okay, now we have Bhashini. Bhashini 1 to 20, right? Okay, let's start. Saubhadrascha. Saubhadrascha Mahabahu. Bahu. Bahu. Shankhandadmo. Shankhan. No, not Shankhan. Shankhan. Shankhandadmo Prithak. Sagosho Not Gosho. Ghosho. Mahaprana. Sagosho Dhartarashtrana Hedayane Vyadarayat Nabhashya Prithivim Jaiva Prithivim Jaiva. Thank you, Kriyansh. Hari Om. Hari Om. Hari Om, darling. Hari Om. Darshan, you also have Hari Om. Darshan, you have some more time, right? Tumulo Vyanunadayan Atha Vyavasthitan Drishva Dhartarashtraन् Kapidhvajah Pravritte Shastra Sampate Danurudya Tataha. Tataha. Who is answering this? Tataha. Tataswete Taye Yukte. Okay, one more Tataha. Tatasanjanayan Harsham. That is Tasya Sanjanayan Harsham. This is Tata. Tatashankascha Bhairyacha. Panavanaka Gomukha. Gomukha. Mahaprana. Gomukha. Sahasaivavyahanyanta. Sashabdastu mulo bhavat. Bhishma Bhirakshitam. Bhishma Virakshitam. Ayaneshu te sarveshu. No.
भीष्माभिरक्षितम्. भीष्ममेव बलं भीष्माभिरक्षितम्. बलं भीष्माभिपर्याप्तं त्वदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिता भागं डार्लिंग. यथा भागमवस्थिताः अवस्थिताः. स्थि महाप्राण ताल्पप्राण. स्थिताः स्थिताः. भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि हृदयानि हृदयानि व्यदारयत् नभश्च पृथिवीं चैव महाप्राण. पृथिवीं चैव नभश्च पृथिवीं चैव तुमुलो व्यनुपादयन् अथ व्यवस्थितान् दृष्ट्वा. No, darling. You are saying athavyavasthitan. It is athavyavasthitan. Mahaprana. अव्यवस्थितान् Atha is also Mahaprana. अव्यवस्थितान् दृष्ट्वा महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव not ha. Pa. पाण्डवश्चैव पाण्डवश्चैव धनुरुद्यम्य पाण्डव. No, darling. No, darling. Everything is everywhere. Okay, let us start from Paryaptam. We'll do that whole thing. पर्याप्तं त्रिदमेतेषां बलं भीमा. Not bhalam. बलं भीमा रक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः. What happened? Got tired? No, I got so tired. Okay, don't lean back. Come forward and keep spine straight. यथा भागमवस्थिताः. Then यथा भागमवस्थिताः स्थिताः. Join your hands. भीष्ममेवाभिरक्षन्तु भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि अयनेषु No, darling. तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः. महाप्राण. कुरुवृद्धः पितामहः स्योहनादो विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त. Don't say anything, yeah? Sahasaivaabhya. No, my dear. Bhya. Mahaprana should happen, no? सहसैवाभ्यहन्यन्त सशब्दस्तु मूलो भवत्. Bha Mahaprana, no, darling? सशब्दस्तु मूलो भवत् ततश्वेतैः. Not tatha, darling. Ta alpa prana. Tatashvetair.
ततः Not श्वेतै her, darling. The alpa prana. Tata shvetai. ततः श्वेतैः ये युक्ते महति स्यन्दने स्थितौ Sthitau. स्थितौ Sthi mahaprana. Tau alpa prana. स्थितौ स्थितौ No. Sthitau. स्थितौ माधव Mahati syandane. Sthi mahaprana. Tau alpa prana. Sthitau. माधव No, darling, you say that line. Sthitau, you say that word. महति स्यन्दने स्थितौ Sthitau, mahaprana, sweetheart. महति स्यन्दने स्थितौ Okay, go ahead. माधव पाण्डवश्चैव देव्यौ शङ्खौ प्रदत्मतुः पाञ्चजन्यौ ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं Bhimakarma. भीमकर्मावृकोदरः Good. Baby, your memory is not an issue at all, but Mahapranas still have not happened, no, darling. What happened? Where is the issue? Why are you not able to do it? Your competition is tomorrow. Can you sit and work out? Give me audios of 5 verses. Put your heart into it. Make audios of 5 and post it on our WhatsApp group. So you have 20 verses. I'll need 4 audios from you. 1 to 5, 6 to 10, 11 to 15, 16 to. But before you simply don't give me the audio. First you look into the book or you just first reflect. Get the Mahapranas. Memory is a fantastic, darling. Mahaprana has to be on place. Otherwise you will lose more marks. Okay. Take care. Bless you abundantly, but don't go yet. Let Bhavika come. Bhavika, you will work with her and help her for the Mahaprana and make her do the 4 audios. Let us help her out. Okay, you can start. Sughosha. सुघोषमणिपुष्पकौ काशश्च परमेश्वासः भीमार्जुनसमायुधि What happened, dear? काश्यस्य परमेश्वासः भीमार्जुनसमायुधि. काश्यश्च परमेश्वासः शिखण्डी च Continue. शिखण्डी च महारथः Shikhandi only, not D. शिखण्डी च महारथः दृष्टद्युम्नो विराट Ulta. Drishtadyumno. The first Mahaprana, then Alpa Prana. धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयश्च हर्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः Dhartarashtraणाम्. सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् धार्तराष्ट्रस्य दुर्बुद्धेः not Durbhu. दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं द्विदमेतेषां देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा
पौण्ड्रं दद्मः शङ्खं ख महाप्राण हेमकर्मा वृकोधरः वृकोदरः वृकोदरः युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ सञ्जय उवाच which one? The 24th one or the starting second? 24. सञ्जय उवाच एवमुक्तो ऋषिकेशः देवदत्तं एवमुक्तो ऋषिकेशः गुणाकेशेन भारत केशेन भारत You are knowing it. You are knowing it. एवमुक्तो सेनयोरुभयोर्मध्ये स्थापयित्वा महाप्राण सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तम महाप्राण रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति. Good. Now we will do a quick one. We will, you guys are 5 in number. Quickly chant. Nitya has to go at 6:30, right? Nitya, you chant 1 to 5. Vismay chant 6 to 10. Shrikar 11 to 15. Sanya 16 to 20. Bhavika 21 to 25. Quickly we'll do a parayana. And Nitya, when you have to leave, you chant your verses and you can go for your class. Okay, 1 to 5. All keeping spine straight, closed eyes, joined hands, facial expressions very calm and pleasing. ॐ श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महीश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चैकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैभ्यश्च नरपुङ्गवः। Very good. All clear. युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमे तेषां बलं भीमाभिरक्षितम्। Very good.
अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं गुरुवृद्धः पितामहः सिंहनादं विनद्योच्छैः शङ्खं दध्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तुमुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खं भीमकर्मावृकोदरः Very good. अनन्तविजयो राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च Again, Drishta from there. धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् सघोषोद्धार्तराष्ट्राणां हृदयान् व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितां दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते संजय अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान् निरीक्ष्येऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहम् ययेते च समागताः संजय उवाच Then Dhartarashtrasya धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति. Excellent. So when you all finish till the last verse, then you have to just pause saying at Hari Om, like that. If you want to say Shri Gurubhyo Namaha Hari Om again, please do it. But you should not just say Kuruniti and stop. You should say Hari Om. You end it. Or Hari Om, Shri Gurubhyo Namaha Hari Om. Like that you should end also. Okay. Fair enough. All the best to you, my kids. And y'all are the shining stars. But still don't waste tomorrow's day. Practice tomorrow also well. Tomorrow we don't have any session with me. I wouldn't be able to have a slot. There are so many other things happening. But yes, Lord Krishna is with all of you. All the best from my heart. Hari Om, kids. You can leave. Okay. Hari Om, darling. Hari Om, Varsha ji. I mean, now there will be a void because this time will be classes, no, all the time. So we'll be looking forward to it. From now on, again a void until we see you, Varsha ji. Oh my But I will try and join the other classes. If all the kids want, we should continue the remaining of the chapter and continue the Gita learning for pronunciation, not for memorizing.
then complete the whole Gita only with pronunciation, not memorizing. Something that way can happen. Let's see. Yeah. Because I also wanted a kids class, but kids and adults mix only, no meaning, no nothing, no memorizing, Okay. nothing. Yeah. Just Yeah. simply pronunciation. We can continue one. You can count me as another kid. I won't disturb, I promise. I will definitely count though. Not a disturbance at all. Yeah. I think I'll put it in the group, whether if anybody wants to come, then we can complete the chapter. Because some are Definitely 10, will some count are us. 20, somewhere 25. Yeah. And then we continue second, third chapter, we keep going. Only Lovely. pronunciations. We'll see. I'll put it in the group and see if Okay, parents want Prashaji. to join also, let them join a new class for Gita. We'll see some more. Okay, so now you complete the chapter. They chanted till 25, 26 you complete. Okay. Tatra pashyat sthitan parthah pitrinatha pitamahan acharyan matulan bhratran putran pautran sakhyus tata. Sakhyams tatha. I am just getting confused there. Okay, sakhins tata. Correct? Right? No. Tatha, no? Tatha. Okay. Sakhyus tatha. Okay. Putran pautran sakhyus tatha. Shvashuran suhrudaschaiva senayorubhayorapi tan samikshya sakaunteyaha sarvan bandhun avasthitan सर्वान् बन्धून् अवस्थितान् कृपया परय कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमौ स्वजनौ कृष्ण युयुत्सुं Swajanam Krishna. Okay, yeah. दृष्ट्वेमौ स्वजनं कृष्ण युयुत्सुं समुपस्थितम् आचार्याः पितरः पुत्राः सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगाः सुखानि च त इमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च एतान्न हन्तुमिच्छामि आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुम् धार्तराष्ट्रान् स्वबान्धवान् स्वजनौ हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः
कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथन्न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमा अहो बत महत् पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ श्रीकृष्णार्पणमस्तु Excellent. Well done. All Pranam thanks Kishan to you, also. Varsha ji. Oh, you memorized your Memorizing is different. The class, the teaching is different, Varsha ji. You know, your efforts, like how you're so much interested in all of us. Somehow I just feel the connection. It's all his kripa, no? It's so nice. Kids are also fantastic. And even Padmini ji, she has come up so well now. Her memory is so good. So nice. So nice. Good. Good. Your chanting is powerful. Excellent. So yes, looking forward for the first prize now. I'm going to just focus on my Gita, Varsha ji. Yes, yes. That is only the way forward. Phala he will give. Yes. Yes. Phala he will give. And you are doing excellent. You and Sanya practice by asking each other, going for the third pada, fourth pada, middle word, anyhow. Means it just sits over there. Okay. Okay. Good. Let us end the session. Wishing you all the best. Thank you so much, Varsha ji. My If you were pleasure. here, I would have hugged you. A virtual hug. Zoom hug, Zoom hug. Zoom hug. Let's end the session. Om. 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 Hari Om. Hari Thank Om, Varsha ji. you. Bye. Thank you. All the Thank you. best. All the Thank you best. so much. Thank you. Bye. Bye.